येषु निर्विशेषब्रह्मण्य परमार्थः अन्यत् सर्वं मिथ्याभूतं बन्धुश्च अपरवाञ्छितः तच्च वाक्यजन्यवस्तुयाथात्म्यज्ञानमात्रं निवर्त्य तन्निवृत्तिरेव मोक्ष इति वदन्ति इति अद्वैतमतम् अनुवदति भाष्यकारः। निर्विशेषब्रह्मात्रं ब्रह्मण्य परमार्थः अन्यत् सर्वं ब्रह्म व्यतिरिक्तं सर्वं मिथ्याभूतम् बन्धः अपि अपरमार्थः स च बन्धः वाक्यजन्यं यत् वस्तु याथात्म्यज्ञानं तन्मात्रेण निवर्त्यते तदपेक्षया अधिकं किञ्चित् नापेक्षितम्। तत्र बन्धनिवृत्तिरेव मोक्षः मिथ्याभूतस्य बन्धस्य या निवृत्तिरस्ति सैव मोक्षः इति वदन्ति। तेषां पक्षे ब्रह्मज्ञाने शूद्रादेः अनधिकारः वक्तुं न शक्यते। तेषां पक्षे शूद्रादीनामपि अधिकारः वक्तव्यः एव भवति। आदिशब्देन स्त्रियः स्त्रीणामपि ब्रह्मविद्यायाम् अधिकारः नास्ति। तर्हि मैत्रेयी प्रभृतयः स्त्रियः अधिकृताः दृष्टाः चेत् तद् युगान्तरविषयः। इदानीं तावत् स्त्रीणां ब्रह्मविद्यायाम् अधिकारः नास्त्येव। तत्र वक्तव्यम् अद्वैतिना अनुपनीतस्य अनधीतवेदस्य अश्रुतवेदान्तवाक्यस्य कथं ब्रह्मविद्यायाम् अधिकारः भवति शूद्रस्य इति सा वदति। सिद्धान्ती वदति अयम् अनुपनीतः एव अनधीतवेदः अश्रुतवेदान्तवाक्यः तथापि यस्मात् कस्माचित् पुरुषात् निर्विशेषचिन्मात्रं ब्रह्मैव सत्यम् अन्यत् सर्वं मिथ्या इति शृणोति। कश्चित् जनः वदति ब्रह्म सत्यं जगन् मिथ्या इति ब्रवीति। तद् वाक्यं श्रुत्वा तस्य याथात्म्यज्ञानम् अयं प्राप्नोति। बन्धनिवृत्तिस्तु जायते एव। तर्हि शूद्रादिनेः ब्रह्मविद्यायाम् अधिकारः इति कथं भविष्यति? अत्र प्रश्नः भगवतः भाष्यकारस्य पक्षे ब्रह्मविद्याशब्देन उपागमः। अत्र ब्रह्मविद्यायाम् अधिकारः वक्तुं न शक्यते इति उच्यते किल। तत्र ब्रह्मविद्याशब्देन ब्रह्मज्ञानं तत्तत् मतभेदेन ब्रह्मज्ञानं भिन्नं किल। वाक्यात् ज्ञानं भवति। तद् ज्ञानं यदि निवर्तकं तर्हि कश्चित् पुरुषः वदति ब्रह्मसत्यं जगन्मिथ्या इति वदति। तद्वाक्यश्रवणमात्रेण जायमानात् ज्ञानात् बन्धनिवृत्तिं जायते किल। तर्हि शूद्रः अनधिकृतः इति कथं वक्तुं शक्यते? तत्र वदति अद्वैती तत्त्वमस्यादि वाक्यजन्य ज्ञानमेव अविद्यानिवर्तकं भवति। तत्त्वमस्यादि वाक्यश्रवणे शूद्रादेः अधिकारः नास्ति। अतः तत्त्वमस्यादिवाक्यजन्य ज्ञानं शूद्रस्य न भवति इति कृत्वा ब्रह्मज्ञाने शूद्रादिः अनधिकृतः इति वदति। ज्ञानम् अपेक्षितम्। ज्ञानम् अपुरुषतन्त्रम्। सामग्री अस्ति चेत् ज्ञानं भवति। पुरुषेण नियन्त्रितुं न शक्यते। अपुरुषतन्त्रम्। पुरुषनियाम्य भिन्नम् इत्यर्थः। ज्ञानं पुरुषेण नियन्तुं न शक्यते। ज्ञायते वा? तदेव अत्र उच्यते
तत्त्वमस्यादिवाक्येन ज्ञानं भवति, तज्ज्ञानमेव निवर्तकम्। लौकिकवाक्येन यद् तादृशमेव ज्ञानं भवति तद्वाक्यं तत् ज्ञानं न निवर्तकम् इति वक्तुं न शक्यते, ज्ञानस्य एकाकारत्वात्। सः वदति, भोः ज्ञानं तु अपरुषमन्त्रं स्वीकरोमि, परन्तु वेदवाक्योत्थ वस्तुयाथात्म्यज्ञानमेव निवर्तकम् इति मया उच्यते। वेदवाक्यश्रवणे शूद्रस्य अधिकारः नास्ति किल चेत् तत्र वदति येन केनापि वस्तुयाथात्म्यज्ञाने सति भ्रान्तिनिवृत्तेः इति। वस्तुयाथात्म्यज्ञानं येन केनापि वाक्येन जायेतां, भ्रान्तिस्तु निवर्तते एव, भ्रान्तिः निवर्तते एव। निर्विशेषं चिन्मात्र ब्रह्म परमार्थः, अन्यत् सर्वं मिथ्या इति पौरुषेयवाक्यम् अस्ति। तस्मादपि तादृशमेव ज्ञानं जायते, भ्रमनिवृत्तिरपि जायते एव। तदेव उच्यते नेदं रचितमिति ज्ञानं पौरुषेयवाक्यजन्यं भवति। तद्वाक्यजन्यज्ञानात् ब्राह्मणस्य यथा सुक्तिरचितभ्रान्तिः निवर्त्यते, तथा शूद्रस्यापि शुक्तिरचितभ्रान्तिः निवर्तते। तद्वत् वैदिकवाक्यात् जायमानं ज्ञानमेव अविद्यानिवर्तकम्, लौकिकवाक्यात् जायमानं ज्ञानम् अविद्यानिवर्तकम् इति भेदः वक्तुं न शक्यते। लौकिकवाक्यात् जायमानं ज्ञानम् अविद्यानिवर्तकं न भवति इति भेदः वक्तुं न शक्यते। यथा पौरुषेयादपि आप्तवाक्यात् शुक्तिकारचितादिभ्रान्तिः ब्राह्मणस्य शूद्रादेरपि निवर्तते। तद्वदेव शूद्रस्यापि वेदवित् संप्रदाय अवगतवाक्यात् वस्तुयाथात्म्यज्ञानेन जगद्भ्रमनिवर्तिनी भविष्यति। कश्चित् वेदवित् ब्राह्मणः ब्रह्मसत्यं जगन्मिथ्या इति शूद्रम् आहूय वदति। तदानीं यद् ज्ञानं भवति तद् ज्ञानम् अविद्यानिवर्तकं कुतो न भवति। सः वदति न चास्य उपदिशेत् धर्मं न चास्य व्रतमाचरेत् इत्यस्ति किल, मनुस्मृतौ न चास्य उपदिशेत् धर्मम् इत्यस्ति। अतः तस्य उपदेशं ब्राह्मणः न करोत्येव किल चेत् प्रश्नः ज्ञायते वा? अयं ब्राह्मणः वेदवित् सम्प्रदाये समागतः, स्वयं वेदवाक्येन तादृशज्ञानम् आसादितवान्, सः जनः शूद्राय न उपदिशति, न चास्य उपदिशेत् धर्मम् इति मनुस्मृतेः सत्त्वात् चेत् तत्र वदति तत्त्वमस्यादिवाक्येन ब्रह्मत्वभावः, ब्रह्मणः आत्मभावः, ब्रह्मणो जीवभावः येन अवगतः वर्तते। नाम तत्त्वमस्यादिवाक्योऽर्थ ज्ञानवान् यः पुरुषः सः पुरुषः वेदशिरसि वर्तमानः, सः पुरुषः वेदशिरसि वर्तमानः। अतः दग्धाखिलाधिकारः भवति। निषेधशास्त्रस्य सः किङ्करः न भवति। दग्धाखिलाधिकारत्वात् ब्रह्मज्ञानाग्निना मुनिः वर्तमानश्रुतेर्मूर्ध्नि नैव स्यात् वेदकिङ्करः इति नैष्कर्म्यसिद्धौ उक्तम्। दग्धाखिलाधिकारत्वात् ब्रह्मज्ञान अग्निना मुनिः, ब्रह्मज्ञान अग्निना सर्वोऽपि अधिकारः दग्धः। अधिकारो नाम पापम्। वर्तमानः श्रुतेः मूर्ध्नि नैव स्यात् वेदकिङ्करः इति दग्धाखिलाधिकारत्वम् उक्तम्। अतः
शूद्रस्य सः उपदिशति चेत् को दोषः तस्य? अतिक्रांत निषेधैर्वा कैश्चिदुक्ताद् वाक्यात् शूद्रादेः ज्ञान उत्पद्यते एव। अतिक्रांत निषेधाः दग्ध अखिल अधिकाराः केचित् ते वदन्ति शूद्रं प्रति तत्र ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्म एव नापरः इति वदन्ति। ते वदन्ति इदं वाक्यं श्रुत्वा तस्य ज्ञानं भवत्येव। अनन्तरं सः वदति अद्वैती शुक्तिकायां रजतभ्रमः वाक्यजन्यज्ञानात् निवर्तते। तद्वत् पौरुषेयवाक्यजन्यज्ञानात् जगद्भ्रमः न निवर्तते। अयमाशयः तत्त्वमस्यादि वाक्योत्थाधि निवर्तिका भवति। तत्त्वमस्यादि वाक्योत्थायाधि सा जगन्निवर्तिका बन्धनिवर्तिका इति स्वीक्रियते। तादृशवाक्यज्ञानवान् यः दग्धाखिलाधिकारः सः शूद्रस्य उपदिशति चेदपि स उपदेशः पौरुषेयः। पौरुषेयवाक्यं किल तेन उच्चार्यते। पौरुषेयवाक्यजन्यज्ञानस्य अविद्यानिवर्तकत्वं नास्ति इति वयं वदामः चेत् तर्हि उच्यते तर्हि एवमहं वदामि कुतः भवता एवम् उच्यते चेत् अनुभवः। कश्चित् शूद्रः अवगच्छति ब्रह्मसत्यं जगन्मिथ्या इति अन्यस्मात् तस्य भ्रमनिवृत्तिः अस्माभिः न दृष्टा किल। सः सांसारिककार्याणि कुर्वन्नेव अस्ति अनन्तरमपि इति चेत् तर्हि तत्त्वमस्यादिवाक्यजन्यज्ञानानन्तरं जगद्भ्रमः निवृत्तः ब्राह्मणानाम् इति भवता दृष्टं वा? तदपि नास्ति। तत्त्वमस्यादिवाक्येन ब्रह्मसत्यं जगन्मिथ्या इति ज्ञायते चेदपि ज्ञानिनः कथं वर्तन्ते? अन्ये यथा वर्तन्ते तथैव वर्तन्ते। तत्त्वमस्यादिवाक्यश्रवणसमनन्तरं ब्राह्मणस्यापि जगद्भ्रम अनिवृत्ते तत्र वदति तथा नास्ति। तत्त्वमस्ति आदिवाक्यं प्रयुक्तं तत्र श्रवणं जातं मननं जातं निधिध्यासनं जातम्। अनन्तरं निधिध्यासनेन द्वैतवासनायाः निवृत्तिर्जाता। तदानीमेव तत्त्वमस्यादिवाक्यं वाक्यार्थज्ञानं जनयति इति पक्षः इदानीं मानीयते। सामान्यतः एकः पक्षः अस्ति वाक्याद्वाक्यार्थज्ञानम् इति। सपक्षः एतावत्पर्यन्तं स्वीकृत्य विचारितः। इदानीं वाक्याद्वाक्यार्थज्ञानं वाक्यश्रवणानन्तरं जायमानं यत् वाक्यार्थज्ञानं तद् न निवर्तकम्। किन्तु श्रवणमनननिधिध्यासनक्रमेण निधिध्यासनेन जायमानं यत् ज्ञानं तदेव निवर्तकम् इति स्वीकुर्मः इति चेत् निधिध्यासनेन द्वैतवासनायां निरस्तायामेव तत्त्वमस्यादिवाक्यं निवर्तकज्ञानम् उत्पादयति। तावत्पर्यन्तं यद् वाक्यार्थज्ञानं निवर्तकम् इत्युच्यते तद्वाक्यार्थज्ञानं तत्त्वमस्यादिवाक्येन न जातमेव इति चेत् तर्हि एवं स्वीकुर्मः ब्रह्मसत्यं जगन्मिथ्या इति केनचित् श्रावितं। तत् श्रवणानन्तरम् अस्ति जगद्ब्रह्मः न निवृत्तः किल इति चेत् तेनापि निधिध्यासनपर्यन्तं यदि क्रियते तदानीमेव इदं लौकिकवाक्यं भ्रमनिवर्तकं वाक्यार्थज्ञानं जनयिष्यति इति वयं वदामः।
निदिध्यासनं हि नाम ब्रह्मात्मभाव अभिधायि वाक्यं यदर्थ प्रतिपादन योग्यं तदर्थ भावना सैव विपरीतवासनान् निवर्तयति इति दृष्टार्थत्वं निदिध्यासनविधेये ब्रूषे। तत्र प्रश्नः क्रियते तेन शूद्रस्य निदिध्यासने कथम् अधिकारः भवति। शूद्रः वाक्यश्रवणसमनन्तरं वर्णादिकं कृत्वा निदिध्यासनं यदि करोति तदानीं द्वैतवासना निवर्तते। तदानीमेव द्वैतवासनायां निरस्तायाम् इदं वाक्यं शूद्रस्य वाक्यार्थज्ञानम् अविद्यानिवर्तकं जनयति इति भवान् वदति। तत्र अद्वैती वदति शूद्रस्य निदिध्यासने अधिकारः नास्ति किल इति। तत्र उच्यते निदिध्यासनं नाम भावना किल। तत्र ब्रह्मात्मभाव अभिधायि वाक्यं यदर्थ प्रतिपादन योग्यं तदर्थ भावना। ब्रह्मात्मभाव अभिधायि वाक्यं किं तत्त्वमसि अयमात्मा ब्रह्म इत्यादि वाक्यं तदर्थ विषयकं ध्यानं निदिध्यासनम् इत्युच्यते। यदि ब्रह्मात्मभाव अभिधायि वाक्यं लौकिकं स्यात् तदर्थ विषयक भावनापि निदिध्यासनं भवितुमर्हति। अतः निदिध्यासने शूद्राणाम् अधिकारः नास्ति इति वक्तुं न शक्यते। सैव विपरीतवासनां निवर्तयति इति दृष्टार्थत्वं निदिध्यासनविधेये ब्रूषे। भवतैव किल दृष्टार्थत्वं निदिध्यासनविधेये उच्यते। दृष्टार्थत्वं यदि उच्यते भवता तदानीं निदिध्यासनं शूद्रस्य नास्ति इति वक्तुं न शक्यते। अदृष्टार्थमिति उच्येत तदानीं तावत् तस्य अधिकारः नास्ति इति वक्तुं शक्नुमः। व्रीहिं प्रोक्षते इत्यस्ति तत्र शूद्रस्य अधिकारः नास्ति। कुतः? प्रोक्षणं मन्त्रालयेन न ज्ञायते। प्रोक्षणम् अदृष्टार्थं तत् कथम् अनेन कर्तुं शक्यते। परन्तु लौकिककार्येषु तेषाम् अधिकारः वर्तते। तदेव उच्यते विपरीतवासनान् निवर्तयति इति दृष्टार्थत्वं निदिध्यासनविधेये ब्रूषे। वेदानुवचनादीन्यपि विविधिषोत्पत्तावे उपयुज्यन्ते। तत्र समेतं वेदानुवचनेन इत्यादिकमस्ति किल। तत्र वेदानुवचनादीनि कर्माणि विदुषा उत्पत्तौ उपयुज्यन्ते इति भवतां सिद्धान्तः किल। तर्हि ब्रह्म उपासने यज्ञादीनि सन्निपत्त्युपकारकाणि इति अस्माकं मते शूद्रस्य अनधिकारः भविष्यति। भवतां पक्षे विविधिषापर्यन्तमेव तत्र विविधिषोत्पत्तिपर्यन्तमेव कर्मणां व्यापारः। विविधिषोत्पत्तौ जातायां कर्मणि अनावश्यकानि। शूद्रस्य विविधिषा जाता अतः कर्मणि यज्ञादि कर्मणि तस्य अधिकारः नास्ति चेदपि चिन्ता नास्ति। विविधिषा तु जाता किल। विविधिषा तु जाता किल। कस्यचित् जनः कस्यचित् पुरुषस्य ओदनः नास्ति सः पाकं करोति ओदनं सम्पादयति। यस्य पुरुषस्य ओदनः सिद्धः भवति सः ओदनं करोति वा ओदनार्थं पाकं करोति वा। तदेव अत्र उच्यते विविधिषायां शूद्रस्यापि जातायां पौरुषे वाक्या निदिध्यासनादिभिः विपरीतवासनायां निरस्तायां ज्ञानम् उत्पत्स्यते। विविधिषा तु जाता लौकिकवाक्यात् वाक्यार्थज्ञानं द्वैतवासनायां निदिध्यासनेन निवृत्तायां सत्यां जायेत। को नाम वारयति। तेनैव अपारमार्थिकः बन्धः निवर्तिष्यते। एतावत्पर्यन्तं किमुक्तम्? अद्वैतिनां पक्षे अपशूद्राधिकरणं न सङ्गच्छते। शूद्रादीनामपि अधिकारः भवत्येव इति। अथवा इति प्रकारान्तरेण आपत्तिं करोति। तर्कानुगृहीतात् प्रत्यक्षादनुमानाच्च
निर्विशेष स्वप्रकाश जन्मांतर प्रत्येक वस्तुनि अज्ञान साक्षित्वं तत्कृत विविध विचित्र ज्ञात ज्ञेय विकल्प रूपं कृत्स्नं जगत् अध्यस्तमिति निश्चित्य एवं भूत परिशुद्ध प्रत्येक वस्तुनि अनवरत भावनया विपरीत वासनां निरस्य तदेव प्रत्येक वस्तु साक्षात्कृत्य शूद्रादयोपि विमोक्ष्यन्ते इति मिथ्याभूत विचित्र ऐश्वर्य विचित्र सृष्ट्यादि अलौकिक अनंत विशेष अवलंबिना वेदांतवाक्येन न किंचित् प्रयोजनं दृश्यते इति शूद्रादीनामेव ब्रह्मविद्यायाम् अधिकारः सुशोभनः। अनेनैव न्यायेन ब्राह्मणादीनां ब्रह्मवेदनसिद्धेः उपनिषच्च तपस्विनी दत्तजलाञ्जलिः स्यात् इति इतोपि काठिन्येन आक्षेपं करोति। प्रत्यक्षं प्रमाणम् अनुमानं प्रमाणम् प्रमाणानाम् अनुग्राहकः तर्कः तत्र तर्कः कः तत्र प्रमाणानुपत्तिः प्रमेयानुपत्तिः इत्यादि तर्कः भेदे प्रमाणानुपत्तिः भेदे प्रमेयानुपत्तिः वर्तते। एवञ्च एतादृश तर्कबलेन अनुगृहीतं प्रत्यक्षम् अनुगृहीतम् अनुमानं वा भवतु अत्र कुत्रापि वेदवाक्यस्य अपेक्षा अस्ति। भेदो नाम कश्चित् पदार्थः न्यायविद्युत् निरूपयितुं न शक्यते। अत्र कुत्रापि वेदवाक्यस्य अपेक्षा अस्ति वा नास्ति। तदेव वदति तर्कानुगृहीतत्वात् प्रत्यक्ष अनुगृहीतत्वात् इत्यस्ति वा अनुगृहीतात् इत्यस्ति। अत्र अनुगृहीतत्वात् इति पाठः अस्ति। अनुगृहीतात् तर्कानुगृहीतात् प्रत्यक्षात् अनुमानाच्च निर्विशेष स्वप्रकाश चिन्मात्र प्रत्येक वस्तु निर्विशेष इत्यनेन सर्व विशेष राहित्यम् उच्यते स्वप्रकाशत्वम् उच्यते। स्वप्रकाश चिन्मात्र प्रत्येक वस्तुनि अज्ञान साक्षित्वं वर्तते। अज्ञानं मिथ्यापदार्थः मिथ्यापदार्थस्तावत् ज्ञानाधीनसत्ताकः। अतः अज्ञानस्य ज्ञानाधीनसत्ताकत्वं वक्तव्यम्। किं तद् ज्ञानं चैतन्यम् किं तद् ज्ञानं चैतन्यम् अज्ञानसाक्षित्वं प्रत्येक वस्तुनि स्वीक्रियते। अज्ञानं प्रति साक्षी भवति चैतन्यम्। अज्ञानं यदा साक्षिवेद्यं भवति तदानीमेव संसारः भवति। साक्षिणि यदा अज्ञानं विषयीक्रियते चेत् साक्षिणः काचित् सत्ता भवति। मिथ्याभूतपदार्थस्य ज्ञानाधीना सत्ता भवति चेत् तदानीं किं भवति तत्कृतः भ्रमः भवति कल्पना भवति। तत्कृत विविध विचित्र ज्ञातृज्ञेय विकल्परूपं कृत्स्नं जगत् विविध विचित्र इत्यस्ति। तत्र विविध विचित्र इत्यस्य व्याख्यानं जिज्ञासाधिकरण श्रुतप्रकाशिकायां कृतं वर्तते। वैविध्यं किं रूपं वैचित्र्यं किं रूपं वैविध्यम् इत्यस्य वैचित्र्यम् इत्यस्य च भेदः वर्तते। ज्ञायते वा वैचित्र्यं नाम कार्यकृतौ भेदः वैविध्यं तत्स्वरूपेषु भेदः। बहवः पदार्थाः सन्ति ते विविधाः सन्ति। वैचित्र्यं विविधकार्याणि कुर्वन्ति ते पदार्थाः। तादृश ज्ञातृज्ञेय विकल्परूपं कृत्स्नं जगत् च अध्यस्तम् इति सः निश्चिनोति। ज्ञातं वा एवं निश्चित्य एवं भूत परिशुद्ध प्रत्येक वस्तुनि अनवरत भावनां करोति। अनवरत भावनया
अनवरतभावनानां निधिध्यासनं निधिध्यासनेन विपरीतवासना निरस्यते विपरीतवासनायां निरस्तायां प्रत्येक वस्तु साक्षात् करोति तेषां पक्षे प्रत्येक वस्तु पदेन ब्रह्म उच्यते ब्रह्म साक्षात्कारः भवति एवञ्च शूद्रादीनामपि मोक्षः भवति एव परन्तु अनवरतभावनायाः किं निरासकत्वं तथा नास्ति अनवरतभावनां सः करोति भवतापि किम् उच्यते विपरीतभावना विपरीतवासना ध्यानेन निवर्त्यते इति दृष्टार्थत्वं किल उच्यते अवघातेन वितुषीभावः जायते इत्यत्र वेदस्य आवश्यकता अस्ति वा यदि दृष्टार्थत्वं भवता उच्यते तर्हि वेदस्य अपेक्षा नास्ति अतः अयं शूद्रः जानात्येव अतः शूद्रस्यैव अधिकारः सम्यक् भवति परन्तु वेदान्तवाक्येनापि तत्र निधिध्यासनं कर्तुं शक्यते किल इति चेत् तत्र वदति मिथ्याभूत विविध मिथ्याभूतं विचित्रम् ऐश्वर्यं विचित्रसृष्ट्यादिकम् एतादृश अलौकिक अनंत विशेष अवलंबी वेदान्तवाक्यम् वेदान्तवाक्येषु सृष्टिः उक्ता वर्तते विविधा सृष्टिः उक्ता वर्तते विविधं विचित्रं भगवतः ऐश्वर्यं नाम विभूति गुणा विभूतयश्च उक्ताः सन्ति एते सर्वेपि भेदाः भेदावलम्बिना वेदान्तवाक्येन न किञ्चित् प्रयोजनम् ब्रह्मसत्यं जगन्मिथ्या इति यद्वाक्यमस्ति तद्वाक्यं लौकिकं चेदपि तत् भेदावलम्बिवाक्यं नास्ति वेदान्तवाक्यं तावत् भेदावलम्बिवाक्यमस्ति तादृश भेदावलम्बि वेदान्तवाक्यं श्रुत्वा ततः श्रवणमननादिक्रमेण निधिध्यासनं करोति किल तदपेक्षया लौकिकवाक्यात् निधिध्यासनं करोति किल तदेव उचितं तत्र तु एतादृशं भ्रामक वस्तु किमपि नास्ति अत्र तु भेदावलम्बीनि बहूनि वाक्यानि दृश्यन्ते वेदान्त अपरसंज्ञकासु उपनिषत्सु एवञ्च ब्रह्मविद्यायां शूद्रादीनामेव अधिकारः प्रथमः स्यात् सुशोभनः अपि च अनेनैव न्यायेन ब्राह्मणादीनामपि ब्रह्मज्ञानं सिद्ध्यति किल कश्चित् वदतु ब्रह्मसत्यं जगन्मिथ्या इति वदति ब्राह्मणः शृणोति तस्य अनवरतभावनां करोति मोक्षः भवति तर्हि उपनिषत् व्यर्थः भवति उपनिषच्च तपस्विनी नाम अत्यन्तं करुणाविषयः इत्यर्थः मदेकपुत्रा जननी जरातुरा मदेकपुत्रा जननी जरातुरा नवप्रसूतिर्वरटा तपस्विनी इति नैषधप्रयोगः गतिस्तयोरेष जनस्तमर्दयन् अहो विधे त्वां करुणानुमद्धिनो इति नैषधप्रयोगः तपस्विनी तत्कृतनीतिराद्य सव्रीडमारण्यकथासुतस्थौ अयं तु यादवाभ्युदयप्रयोगः तपस्विनी इति प्रयोगः करुणाविषयवस्तुनि प्रयुज्यते तपस्विनी उपनिषच्च दत्तजलाञ्जलिस्य व्यर्था स्यात् न च वाच्यं नैसर्गिकलोकव्यवहारे भ्राम्यतः अस्य केनचित् अयं लौकिकव्यवहारो भ्रमः परमार्थस्तु एवमेव इति समर्पिते सत्येव प्रत्यक्षानुमानवृत्तौ उत्सा जायते इति तत्समर्पिका श्रुतिः अपि आस्थेयेति न च वाच्यम् इत्यस्य अर्थः
अयं पुरुषः शूद्रः नैसर्गिकलोकव्यवहारे भ्राम्यन् वर्तते। स्वभावतः एव अनादिकालात् लोकव्यवहारे भ्रान्तः अथवा भ्रमणशीलः वर्तते। कश्चित् पुरुषः तस्य सविधे वदति अयं लोकव्यवहारः भ्रमविषयः, परमार्थस्तु ब्रह्मैव निर्विशेषम् इति वदति। तदानीम् अयं जनः प्रत्यक्ष अनुमान वृत्तबुभुत्सावान् भवति। अयं तु एवं वदति, सर्वं भ्रान्तिसिद्धम् इति वदति, प्रत्यक्षेण अनुमानेन च अन्यथा अवगम्यते। तर्हि प्रत्यक्ष अनुमानयोः बोधकत्वं किं रूपम् इति सः अवगन्तुम् इच्छति। अस्याः इच्छायाः मूलं किम् इति चेत् श्रुतिः। कथमिति चेत् सः वदतीति हेतोः तद्विरुद्धतया प्रत्यक्ष अनुमाने भवतः इति तद्वृत्तज्ञानं तद्वृत्त उत्साहस्य न जायते। तस्य वचनस्य मूलं किम्? श्रुतिः किल। अतः श्रुतिं सः ज्ञातुमिच्छति। कश्चित् वदति अयं लोकव्यवहारः ब्रह्मः, ब्रह्मैव सत्यमिति वदति, प्रत्यक्षानुमाने विरुद्धे भवतः। अतः प्रत्यक्षानुमानयोः बोधकत्वं कीदृशमिति अस्य जिज्ञासा भवति। इयं जिज्ञासा किं मूलिका? तद्वचनमूलिका न, तद्वचनस्यापि मूलं श्रुतिवाक्यं किल। अतः सः श्रुतिवाक्यम् अवगन्तुम् इच्छति। श्रुतिवाक्येन विरोधः अस्ति चेदेव प्रत्यक्षानुमानवृत्तबुभुत्सा भवति। अन्यथा अस्य वचनस्य प्रत्यक्षानुमानयोः विरोधः अस्ति चेत् अस्य वचनं सः तृणीकरोति। अयं किमपि वदति प्रत्यक्षतः अनुमानेन च अन्यथा भाति। अयं ब्रह्मसत्यं जगन्मिथ्या इति वदति, अस्य वचनं मया किमर्थं श्रोतव्यम् इति कृत्वा सः गच्छति। लोकेऽपि इदानीं पश्यन्तु, वयं गच्छामः, पुरतः वृक्षः अस्ति, तत्र पत्राणि सन्ति, इदं सर्वम् अस्माकं प्रत्यक्षगोचरः। कश्चित् वदति अत्र वृक्षः नास्ति, फलानि न सन्ति, पत्राणि न सन्ति, एतत् सर्वं मिथ्याभूतम् इति कश्चित् वदति चेत् वयं किं वदामः? अयं तु किमपि प्रलपति इति। परन्तु अयं प्रत्यक्षानुमान बोधकत्वविचारं कर्तुम् इच्छति किल। कदा कर्तुम् इच्छति? मूलभूतश्रुतिः अस्ति चेदेव कर्तुम् इच्छति। अस्य वचनस्य मूलभूता श्रुतिः मया ज्ञातव्या, तदानीमेव अत्र इयं मूलभूता श्रुतिः ज्ञायते चेदेव अस्य बुभुत्सा जायते। मूलभूता श्रुतिः अस्य न ज्ञायते चेत् बुभुत्सा न जायते। अयं स्वकार्यं कुर्वन्नेव अस्ति इति पूर्वपक्षिणः अभिप्रायः। अतः शूद्रस्य अनधिकारः। सिद्धान्तिनः अभिप्रायः मूलभूता श्रुतिः अत्र का आगता? सांख्यादयः लोकविरुद्धतया वस्तुनिरूपणं कुर्वन्ति वैलक्षण्येन। तदानीं शृण्वतः अस्य प्रत्यक्षानुमानवृत्तबुभुत्सा जायते। अनन्तरं प्रत्यक्षानुमानवृत्तबुभुत्सायां जातायां प्रत्यक्षानुमानाभ्यामेव अयं निर्णयति। प्रत्यक्षानुमानाभ्यामेव अयं निर्णयति ब्रह्मसत्यं जगन्मिथ्या इति। पूर्वे उक्तं किल, भेदादीनां विषये तर्कादिकं तत्र प्रसरति इति। तत्सर्वं प्रसार्य अयं प्रत्यक्षानुमानाभ्यामेव निर्णेष्यति। किमिति? ब्रह्मसत्यं जगन्मिथ्या इति। अस्मिन् स्वप्रकाशे वस्तुनि श्रुतिसमधिगम्यं विशेषान्तरं भवतापि नाभ्युपगम्यते। शूद्रस्य अधिकारः वर्तते इति आक्षेपे किञ्चित् उपोद्बलकं वदति।
एवं भूते स्वप्रकाशे वस्तुनि श्रुति समधिगम्यं विशेषान्तरं च नाभ्युपगम्यते। एवं भूते स्वप्रकाशे वस्तुनि श्रुति समधिगम्यं विशेषान्तरं च नाभ्युपगम्यते। श्रुति समधिगम्यं विशेषान्तरं न स्वीक्रियते। अध्यस्त अतद्रूप निवर्तनी श्रुति तन्मते भवतां मते श्रुतेः किं कार्यम्? अध्यस्तं यद् अतद्रूपं ब्रह्मणि अविद्यमानं रूपं तस्य निवर्तकं श्रुतिवाक्यम् इति भवतां मते स्वीक्रियते। एवञ्च शूद्रस्य अधिकारे अरूपत्तिर्नास्ति इति। यदि श्रुत्यैकसमधिगम्यम् अपहतवात्मत्वादिकं ब्रह्मणि स्वीक्रियते तर्हि शूद्रस्य कथम् एतत् ज्ञानं भवति इति प्रश्नः कर्तुं शक्यते किल? अतः श्रुतौ शूद्रस्य अधिकाराभावेपि न क्षतिः। अध्यस्थ अतद्रूपनिवर्तिनी इति किल श्रुतिः स्वीक्रियते, तर्हि अतद्रूपनिवर्तकत्वं जगन् मिथ्या इति वाक्येनैव लौकिकेन सम्भवति इति अभिप्रायः। न च तथा आत्मनः आनन्दरूपता ज्ञान उपाय ज्ञानाय उपनिषदाख्येय चिद्रूपताया एव सकलेतर अतद्रूप व्यावृत्ताया आनन्दरूपत्वात् न इदं ब्रह्म सत् तस्य आनन्दरूपत्वं ज्ञातव्यं। तदर्थम् उपनिषत् अपेक्षिता वर्तते इति तत्रोच्यते। चिद्रूपताया एव सकलेतर अतद्रूप व्यावृत्ताया आनन्दरूपत्वात्। चिद्रूपत्वमेव सकलेतर अतद्रूप व्यावृत्तं चिद्रूपत्वमेव सकलेतर अतद्रूप व्यावृत्तम् आनन्दरूपम् इत्युच्यते। आनन्दः ब्रह्म इत्युच्यते। आनन्दत्वं नाम कश्चित् धर्मो वा कोऽपि नास्ति भवतां मते। असुखव्यावृत्तिः आनन्दत्वं। सकलेतरव्यावृत्तिसाधकयुक्त्यैव सकलेतरव्यावृत्तिसाधकयुक्त्यैव आनन्दत्वमपि ज्ञायते। तदर्थं श्रुतिः नापेक्षिता। आनन्दत्वं हि असुखव्यावृत्तिः। सकलेतरव्यावृत्तिबोधकश्रुत्या असुखव्यावृत्तिरपि ज्ञायते इति। यस्य तु अत एव मया पूर्वे उक्तम् इदम् अधिकरणम् अत्यन्तं मुख्यं। यस्य तु इत्यत्र स्वसिद्धान्तं सङ्गृह्य भाष्यकारः वदति। अधिकरणेषु कुत्रापि नोच्यते किल? मोक्षसाधनतया वेदान्तवाक्यैः विहितं ज्ञानम् उपासनरूपम् भक्तिरूपमिति नोक्तम्। मोक्षसाधनतया वेदान्तवाक्यैः विहितं ज्ञानं किं रूपम्? उपासनरूपम्। तच्च परब्रह्मभूत परमपुरुषप्रीणनं तच्च भक्तिरूपं वर्तते। परमपुरुषप्रीणनं वर्तते। तच्च शास्त्रैकसमधिगम्यम्। तच्च उपासनं शास्त्रैकसमधिगम्यम्। उपासनशास्त्रञ्च उपनयनादिसंस्कृत अधीतस्वाध्यायजनितं ज्ञानं विवेक विमोकादिसाधनसप्तकमनुगृहीतमेव सोपायतया स्वीकरोति। तत्र उपासनशास्त्रं किं करोति? उपनयनादिसंस्कृत अधीतस्वाध्यायजनितं ज्ञानम् उपनयनादिसंस्कृतेन अधीतः यः स्वाध्यायः तेन जनितं ज्ञानम् विवेक विमोक अभ्यास क्रिया कल्याण अनवसाद अनुद्धर्ष रूप साधन सप्तक अनुगृहीतं भवति। स्वाध्याय जनितं ज्ञानं तथा अनुगृहीतं यदा जायते परंपरया। स्वाध्याय जनितं ज्ञानं तो साधारण ज्ञानं तदेव परंपरया जनितं यत् ज्ञानं विवेक विमोकादि साधन सप्तक अनुगृहीतं यदा भवति तदेव सोपायतया स्वीकरोति। सोपायतया स्वीकरोति तस्य कौन सा
शास्त्रं सोपायतया स्वीकरोति तस्ति। उपासनशास्त्रं स्वीकरोति इति किल पंक्तिः। उपासनशास्त्रं सोपायतया स्वीकरोति तस्ति। उपनयन संस्कृत अधीत स्वाध्यायजनितं ज्ञानं विवेक विमोकादि साधन अनुगृहीतं सोपायतया उपासना अरज्ञानम् अपरज्ञानम् इति गौरवः। अरज्ञानम् अपरज्ञानम् उपायतया स्वीकरोति, तस्य उपायतया स्वीकरोति। विवेक विमोकादि साधन अनुगृहीतं ज्ञानम् उपासनं किल भवति। साधन सप्तक अनुगृहीतं ज्ञानम् उपासनं किल। तल्लब्धि इत्यस्ति। तल्लब्धि न उपासनलब्धि किल। तल्लब्धिर्नाम उपासनलब्धि किल। तर्हि अनुगृहीतं साधन अनुगृहीतमेव ज्ञानं इति उपासनपर्यन्तं जातं। सोपायतया स्वीकरोति इत्युक्ते स्व इत्यनेन शास्त्रं वक्तव्यं। शास्त्र उपायतया स्वीकरोति, शास्त्रप्रतिपादित उपायतया स्वीकरोति। उपासनमेव शास्त्रप्रतिपादित मोक्षोपायतया स्वीकरोति इत्यर्थः। सोपायतया इत्यस्य अन्यः अर्थः वक्तुं न शक्यते। एवं रूप उपासनप्रीतः पुरुषोत्तमः उपासकं स्वाभाविक आत्मयाथात्म्यज्ञान दानेन। अत्रैव स्पष्टतया वदति भगवान्। उपासनं मोक्षसाधनम् इत्यस्य कोऽर्थः। उपासनप्रीतः परमात्मा मोक्षसाधनं सिद्धोपायः। एवं रूप उपासनप्रीतः पुरुषोत्तमः उपासकं स्वाभाविक आत्मयाथात्म्यज्ञान दानेन कर्मजनित अज्ञानं नाशयन् बन्धात् मोचयति इति पक्षः। तस्य यथोक्तया रीत्या शूद्रादेः अनधिकारः उपपद्यते। तस्य यथोक्तया रीत्या शूद्रादेः अनधिकारः उपपद्यते। यथोक्तया रीत्या इत्युक्तौ तत्र तु वेदस्य अपेक्षा वर्तते, उपनयनादि अपेक्षा वर्तते। एवं प्रसक्तानुप्रसक्त अधिकारकथां प्रथमाप्य प्रकृतस्य अंगुष्ठप्रमितस्य भूतभव्य ईश्वरत्वाद्यवगत परब्रह्मभाव उत्तम फलं हेत्वन्तरमाह। अत्र प्रसक्तानुप्रसक्त्या अधिकार कथा परिसमापिता अत्र प्रसक्तानुप्रसक्त्या हृद्यपेक्षया तु मनुष्याधिकारत्वात् इत्युक्तम्। तत्र देवानाम् अधिकारः अस्ति वा इति प्रसक्तम्। अनुप्रसक्तं मधुविद्यायां देवानाम् अधिकारः अस्ति वा न वा इति प्रसक्तम्। तत्र आदित्यवस्वादीनां मधुविद्यायाम् अधिकारः अस्ति वा इति तत्र अयं विषयः अनुप्रसक्तः। तदनन्तरं शूद्रादेः अधिकारः अस्ति वा इति अयमपि विषयः अनुप्रसक्तः। तदेव लिखितमस्ति। देवादीनाम् अधिकारनिरूपणं प्रसक्तम्, इतराधिकरणद्वयम् अनुप्रसक्तम्। एवं प्रसक्तानुप्रसक्त अधिकारकथां परिसमाप्य प्रकृतस्य अंगुष्ठप्रमितस्य भूतभव्य ईशितत्वावगत परब्रह्मभाव उत्तम फलं हेत्वन्तरमाह। परब्रह्मभाव उत्तम फलं हेत्वन्तरम् अत्र प्रदर्शयति। कम्पनात् इति अंगुष्ठमात्र पुरुषो मध्यात् परितिष्ठति। अंगुष्ठमात्र पुरुषोऽन्तरात्मा इत्यनयोर्वाक्योर्मध्ये इदं किञ्चित् जगत् सर्वं प्राणयेयति निःसृतं महद्भयं वज्रमुद्यतम् एतद्विदुरमृतास्ते भवन्ति इति। तत्र कठोपनिषत् विषयः प्रमिताधिकरणे। कठोपनिषदि एव
तत्र अंगुष्ठप्रमितं प्रकृत्य तस्मात् तत्र प्राणिनां भयं प्रतिपादितं वर्तते। अतः अंगुष्ठप्रमितः जीवः न भवितुम् अर्हति इत्यभिप्रायः। यदिदं किञ्चित् जगत् सर्वं प्राण एजति विस्तृतं महद्भयं वज्रमुद्यतं येनं विदुः अमृतास्ते भवन्ति इति पूर्णं वाक्यम्। अत्र अंगुष्ठमात्रः पुरुषः प्राणशब्देन निर्दिष्टः वर्तते। प्राणे अंगुष्ठमात्रपुरुषे प्राणशब्दनिर्दिष्टे स्थितानां सर्वेषां ततः निःसृतानां तस्मात् संजात महाभयनिमित्तं येजनं कंपनं श्रूयते। तच्छासन अतिवृत्तौ किं भविष्यतीति महतो भयात् वज्रादिव उद्यतात् कृत्स्नं जगत् कंपते इत्यर्थः। अत्र कृत्स्नस्य जगतः अग्निसूर्यादीनां च अस्मिन् अंगुष्ठमात्रे पुरुषे प्राणशब्दनिर्दिष्टे स्थितानां सर्वेषां ततः निःसृतानां तस्मात् संजात महाभयनिमित्तं येजनं कंपनं श्रूयते। तच्छासन अतिवृत्तौ किं भविष्यतीति महतो भयात् वज्रादिव उद्यतात् कृत्स्नं जगत् कंपते इत्यर्थः इति भाष्यम्। येजनं तावत् कंपनं, भयं नाम आगम्य आगामि यद् अनिष्टं तादृश अनिष्टविषयकं ज्ञानं भयं। परतः अनिष्टसंभावना इति व्युत्पत्तिवादे उक्तमस्ति। आगामि अनिष्टविषयकज्ञानं भयम्। तस्मात् ज्ञानात् दुःखरूपात् किं भवति? येजनं भवति इति। येज कंपने इति धातुः इति। श्रुत्यर्थवर्णनकाले भगवता एवम् उक्तमस्ति, पुरुषे अंगुष्ठमात्रे प्राणशब्दनिर्दिष्टे स्थितानां सर्वेषां ततः निःसृतानाम् इति षष्ठ्यन्तनिर्देशः कृतः। षष्ठ्यन्तनिर्देशस्तावत् अर्थानुवादः। श्लोकार्थः तथा नास्ति, अन्वयार्थः तादृशः नास्ति। अंगुष्ठमात्रपुरुषः अनुवर्तते। यदिदं किञ्चित् जगत्सर्वं प्राणे तिष्ठति ततः एव निःसृतं वर्तते। एवम् अन्वयः। प्राणे स्थितं ततः निःसृतं यदिदं किञ्च सर्वं जगत् इति अत्र अन्वयः। एतत् सर्वं महद्भयं वज्रम् उद्यतमिव। महतो भयात् वज्रादिव उद्यतात् महद्भयं वज्रमुद्यतम् एतद्विदुः इत्यस्ति किल, तत्र इव इति योजनीयम्। महद्भयं वज्रमुद्यतम् इति सर्वं प्रथमान्तं, पञ्चम्यन्ततया विपरिणतं वर्तते। महतो भयात् वज्रादिव उद्यतात् येजति। प्राणे स्थितं ततः निःसृतं महतो भयात् वज्रादिव उद्यतात् येजति। ये एतद्विदुः ते अमृताः भवन्ति। तस्य विवरणं भयात् अस्य अग्निस्तपति। अस्य अस्मात् यद्भयं तस्मात् भयात् इत्यत्र अस्मात् अस्य इत्यस्य अस्मात् इत्यर्थः। भीत्रार्थानां भयहेतुः इति तत्र पञ्चमी भविष्यति। अस्मात् यद्भयं तस्मात् तत्र भयात् पञ्चमी, तत्र हेतुपञ्चमी।
हेतुपञ्चमी भवति। हेतुपञ्चमी तु न भवति वस्तुतः, तस्य कारणत्वमर्थः। हेतौ इति सूत्रं तृतीयार्थे भवति। हेतुपञ्चमी वक्तव्या चेत् विभाषागुणे अस्त्रियाम् इति सूत्रेणैव भवति। तद् कारणत्वम् उच्यते। एतद् अवधिकं यद्भयं तस्मात् कारणात् अग्निस्तपति, सूर्यः तपति, इन्द्रः वायुश्च भयात् वर्तते। मृत्युः धावति पञ्चमः, मृत्युरपि धावति। अतः इन्द्रः वायुश्च धावति इति योजयितुं शक्यते। अत्र स्थितानां तत्र निःसृतानाम् इति षट्यन्ततया यो निर्देशः सः अर्थानुवादः। तत्र भयं कुतः भवति इति चेत् तच्छासन अतिवृत्तौ किं भविष्यति इति महतो भयात्। तच्छासन अतिवृत्तौ किं भविष्यति इति महद्भयं जायते। अतिवृत्तौ नाम शासन अतिक्रमणे। वज्रादिव उद्यतात् कृत्स्नं जगत् कम्पते। तत्र भयात् अस्य अग्निस्तपति इत्यनेन ऐकार्थ्यं वक्तव्यम्। अतः महद्भयं वज्रमुद्यतम् इत्यत्र पञ्चम्यन्ततया विपरिणामः कृतः। भयात् इति अस्ति तत्र। तद्वत् प्रकृते महद्भयं वज्रम् इत्यत्र भयात् इति वक्तव्यम्। भयात् इत्युक्तौ महतो भयात् इति आगच्छति। वज्रमुद्यतम् इति तस्यैव विशेषणं किल। तर्हि वज्रात् उद्यतात् वज्रतात् वज्रात् महतो भयात् इत्युक्तौ अन्वयः भवति। उद्यतात् वज्रात् इव महतो भयात्। वज्रशब्दः आयुधपरः, अशनिपरः नास्ति। अतः अशनेः उद्यतत्वं नास्ति किल। उद्यतात् आयुधात् आयुधविशेषात् इव महतो भयात् इति। अत्र किञ्चित् स्वारस्यम्। महतो भयात् इत्यस्य उपमानं वज्रादिव उद्यतात् इत्यस्ति। भयं तावत् अन्तःकरणधर्मः अथवा आत्मधर्मः, धर्मभूतज्ञान अवस्थाविशेषः। वज्रम् उद्यतम् इत्युक्तौ वज्रम् आयुधविशेषः। उभयोः कथं तत्र उपमान उपमेयभावः भवितुमर्हति। अतः भयशब्दस्य भयानक इति अर्थवर्णनं कर्तव्यम् इति चेत् तत्र एवम् उच्यते। भयशब्दस्य भयानकम् इति अर्थवर्णनं क्रियते चेत् रक्षणा भविष्यति। अतः भयशब्दस्य भयमेव अर्थः इति। अत्र वज्रशब्दस्य वज्रतुल्ये गौणीवृत्तिः। भाष्यकारैः वज्रात् इव इत्युक्तम् अर्थानुवादरीत्या। वस्तुतः वज्रतुल्ये गौणवृत्तिः। इव शब्दस्तु नास्ति किल। तर्हि वज्रतुल्यात् भयात् भवति। इतः परं कश्चित् प्रश्नः, वज्रं भयस्य कथं दृष्टान्तः भवितुमर्हति। भयं तावत् अव्यवधानेन कम्पनहेतुः, वज्रं तावत् भयद्वारा तद्धेतुः। अतः
वज्रम भयहेतु दृष्टान्तः ज्ञायते वा? वज्रम भयदृष्टान्तः भवितुं नार्हति, भयहेतोः दृष्टान्तः। तर्हि भाष्यकारैः एवं कृतमस्ति, वज्रादिव परमपुरुषात् संजातेन भयेन कृत्स्नं जगत् कम्पते, उद्यतात् वज्रादिव परमपुरुषात् इति वदनीयम्। इदानीं ज्ञायते वा? उद्यतात् वज्रात् इव महतो भयात् इत्यस्ति। भयशब्दस्य भयानकम् भयहेतुः भयङ्करं प्रतिभयम् इति अमरकोशः। भयानकं भयङ्करम् इति प्रयोगः वर्तते किल। तस्मिन् अर्थे तु लक्षणा कर्तव्या, लक्षणा न क्रियते, परन्तु दृष्टान्तदाष्टान्तिकभावः न घटते। किं कर्तव्यम् इति चेत् महतो भयात् वज्रात् इव उद्यतात् महतो भयात् इत्यस्ति। भाष्यकारैः सूक्ष्मतया प्रदर्श्यते, सर्वैरपि एवमेव चिन्त्यते। महतो भयात् वज्रादिव उद्यतादिति तयोः उपमानोपमेये भावः सर्वैरपि चिन्त्यते। शुद्धप्रकाशिकायाम् उक्तं तथा नास्ति। भाष्यपङ्क्तिः सावधानं द्रष्टव्या। भाष्यपङ्क्तिः सावधानं दृश्यते चेत् किं भवति? भाष्यपङ्क्तिः सावधानं दृश्यते चेत् किं भवति? भयहेतौ दृष्टान्तः सः भवति, परन्तु भयशब्दस्य लक्षणा नास्ति। कथम् इति चेत् महतो वज्रात् उद्यतादिव वर्तमानात् परमपुरुषात् संजातेन महतो संजातात् महतो भयात्। तदेव अत्र भाष्ये उक्तमस्ति, निःसृतानां तस्मात् संजात महाभय निमित्तं येजनं कंपनं श्रूयते। तस्मात् नाम प्राणशब्द निर्दिष्टात् संजात महाभय निमित्तं येजनं श्रूयते, कंपनं श्रूयते। एवं तर्हि प्रथमान्तपद सामानाधिकरण्य स्वारस्यभङ्गः इव शब्द अध्याहारश्च स्यात्। तदुभय अनादरेण अर्थवर्णनं किं निबन्धनम् इत्यत्र भयादस्य इति। तत्र भयादस्य अग्निस्तपति भयात् तपति सूर्यः इति अस्ति किल। अस्य भयात् अस्य परमपुरुषात् संजातात् भयात् किल अग्निस्तपति। अतः परमपुरुषः उद्यत वज्र दाष्टान्तिकः इति वक्तव्यम्। परन्तु अग्रे भयशब्दस्य भयानक इति पक्षोपि तत्र प्रदर्शितः वर्तते। अस्माभिः एका रीतिः स्वीक्रियते। भयशब्दस्य भयानक इति अर्थवर्णनमपि स्वीकृतं वर्तते। अयञ्च परस्य ब्रह्मणः स्वभावः एतस्य वा अक्षरस्य प्रशासने गार्गी सूर्याचन्द्रमसौ विदितो तिष्ठतः भीषात्मात् वातः पवते भीषोदेति सूर्यः भीषात्मादग्निश्चेन्द्रश्च मृत्युर्धावति पंचमः इति परस्य पुरुषोत्तमस्य एवं विधम् ऐश्वर्यम् अवगतमस्ति। अतः अत्र भयादस्य अग्निस्तपति इति उक्तं परमपुरुषमेव ज्ञापयति सूचयति इत्युच्यते। अत्र पक्षद्वयोपि उक्त्वा प्रथमपक्षे त्रयो दोषाः, द्वितीयपक्षे चत्वारः दोषाः इति
इति रीत्या श्रुतप्रकाशिकायां विचारः कृतः तत्रैव द्रष्टव्यम्। एवम् अर्थवर्णनम् एकां रीतिमनुसृत्य मया उक्तमस्ति अत्र। इतश्च अङ्गुष्ठप्रवितः पुरुषोत्तमः ज्योतिः दर्शनात् इति। अङ्गुष्ठप्रवितः पुरुषोत्तमः इति इत्यत्र अन्तिमसूत्रं ज्योतिः दर्शनात् इति। तयोरेव अङ्गुष्ठप्रमितविषययोर्वाक्ययोर्मध्ये न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भाति नेमा विद्युतो भान्ति उतोऽयमग्निः तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इति उच्यते। कुत्र अस्ति इदं वाक्यं श्लोकरूपम् इति चेत् अङ्गुष्ठप्रमितविषयकवाक्यद्वयम् अङ्गुष्ठमात्रपुरुषः मध्य आत्मनि तिष्ठति इति एकं वाक्यम्। अङ्गुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः इति अन्यत् वाक्यम्। तयोर्वाक्ययोर्मध्ये पूर्वोक्तं वाक्यं वर्तते इत्युक्तम्। इदं किञ्च जगत् सर्वं प्राणयेजति निःसृतम् इति तत्र वाक्यद्वयं श्लोकद्वयम् अस्ति इत्युक्तम्। तयोर्मध्ये एव इदमपि वर्तते। न तत्र सूर्यो भाति न चन्द्रतारकं कोऽर्थः इति चेत् सर्वाणि तेजांसि परमपुरुषापेक्षया अवराणि। परमपुरुष असाधारणः कश्चित् धर्मः। सर्वतेजश्छादकत्वं। छादकत्वं नाम तत्र परमपुरुषः यदि भाति तदानीम् अन्यानि तेजांसि न भान्ति। सर्वतेजसां छादकत्वम् इदमेव परमपुरुषस्य। अनन्तरं सर्वतेजसां परमपुरुषकारणं न केवलं तत् सर्वतेजसां परमपुरुष अनुग्राहकः। न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति उतोऽयमग्निः। अनेन किम् उक्तं? सर्वतेजश्छादकत्वम् उक्तं। न तत्र तस्मिन् भासमाने अन्यत् सर्वं न भासते। एवं कथनेन तस्य सर्वतेजश्छादकत्वम् उक्तम्। ज्ञातं वा? तमेव भान्तम् अनुभाति सर्वम् इत्यस्ति किल। तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इति। तत्र तावत् किम् उच्यते चेत् तमेव भान्तम् अनुभाति सर्वम् इत्यत्र अनुग्राहकत्वम् उच्यते। परमात्मानमनु सर्वं भाति तस्य भासा सर्वमिदं विभाति इत्यत्र कारणत्वम् उच्यते। सर्वतेजः प्रति तस्य कारणत्वम् उच्यते। आथर्वणे मुण्डकेऽपि इदं वर्तते। परज्योतिष्ठं सर्वस्य परस्य ब्रह्मणः श्रूयते। परञ्ज्योतिरुपसम्पद्य तत्रैव परञ्ज्योतिरुपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते इति। अयमेव श्लोकः आथर्वणे परं ब्रह्म अधिकृत्य श्रूयते इति यदुक्तं तत् एतत् श्लोकविषयकं वाक्यम्। परज्योतिष्ठं तावत् सर्वत्र परस्यैव ब्रह्मणा श्रूयते छान्दोग्ये। परञ्ज्योति उपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते। परञ्ज्योतिः उपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते इति। तन्देवा ज्योतिषां ज्योतिः आयुर्भुवो वासते अमृतम् इति बृहदारण्यके वर्तते। ज्योतिषां ज्योतिः अथ यततः परो दिवो ज्योतिर्दीप्यते इत्यादिषु तत्र अथ यततः परो दिवो ज्योतिर्दीप्यते इत्यत्र दिव्यतेजो विशिष्टत्वम् उच्यते। दिव्यतेजोरूपः यः विग्रहः तद्विशिष्टत्वम् उच्यते। ज्ञायते वा? अनन्तरं तन्देवा ज्योतिषां ज्योतिः इत्यत्रापि तत्र विग्रहद्वारा ज्योतिष्टवे उच्यते।
विग्रहद्वारा ज्योतिष्ठमेव उच्यते। अत्र कश्चित् अंशः विवादं जनयति। न तत्र सूर्यो भाति रतन्त्रतारकम् इत्यत्र ज्योतिष्शब्देन दिव्यतेजो विशिष्टं वस्तु उच्यते वा, स्वयं ज्योतिष्पदार्थः उच्यते। मम तु एवं भाति अत्र उच्यमानं सर्वमपि विग्रहद्वारा भगवतः यज्ज्योतिष्ठं तत्परमेव, तथा सत्येव अनुस्यूतिः भवति। विग्रहद्वारा भगवतो यत् ज्योतिष्ठं तदेव अत्र सर्वत्र वक्तव्यमिति भाति। ज्योतिरधिकरणे विग्रहद्वारा भगवतो यज्ज्योतिष्ठं तदेव उक्तम्। तत् समानतया उच्यते चेत् समानार्थकतया एतानि वाक्यानि यदि प्रयुक्तानि तर्हि सर्वत्रापि एकैव अर्थः वक्तव्यः। भगवतः ज्योतिष्ठं तावत् विग्रहद्वारकमेव इति कृत्वा एवं ग्रन्थः उत्पादनीयः इति भाति। तथा सति परञ्ज्योतिरुपसम्पत्ति इत्यत्रापि ज्योतिषशब्देन ज्योतिरूप विग्रहविशिष्टः इत्येव अर्थः। एवञ्च प्रमिताधिकरणशेषः समाप्तः। इतः परम् आकाशः अर्थान्तरत्वादिव्यपदेशादिति अधिकरणम्। तत्र दहराकाशस्य परब्रह्मत्वं साधितम्। अल्पश्रुतेर्युच्ये तदुक्तम् इति सूत्रेण अल्पश्रुतिः परिहृता। अल्पश्रुतिः कथं सङ्गच्छते दहराकाशे इति चेत् तदुक्तं विचार्यत्वादिति तदुक्तम् इत्यनेन स्मारितम्। अनन्तरं तत्प्रसङ्गेन अङ्गुष्ठप्रमितस्य परत्वं साधितम्। तत्प्रसङ्गादेव प्रमिताधिकरणम् आगतम्। अङ्गुष्ठप्रमितः इति भगवान् उच्यते, भवता तदुक्तम् तस्य व्यापकत्वम् उक्तम्। अङ्गुष्ठप्रमितत्वं तु परस्य नास्ति। भवदैव निचायत्वादिति कथनेन परस्य ब्रह्मणः उपासनार्थम् अल्पायतनत्वम् उक्तम्, वस्तुतः सः विभुः इत्युक्तम् परमात्मनः विषये। तर्हि अल्पत्वं श्रुतमस्ति अङ्गुष्ठप्रमितत्वम्, अतः जीव एव अत्र ग्राह्यः इति पूर्वपक्षः कृतः। समाधानं कृतम्। तत्र प्रसङ्गेन त्रीणि अधिकरणानि आगतानि। इदानीं पूर्वप्रकृतदहरविद्या बुद्धिस्था वर्तते। पूर्वप्रकृतदहरविद्या बुद्धिस्था वर्तते। तदनन्तरम् आकाशो हवै नामरूपयोः निर्वहिता तेरन्तरा इति प्रकरणं जीवपरम् इति शङ्का जायते। दहराकाशः पूर्वमुक्तः। दहराकाशनिरूपणानन्तरम् आकाशो वै नामरूपयोः निर्वहिता इति प्रकरणं वर्तते। तत्प्रकरणं जीवपरम् इति शङ्का जायते। सा शङ्का जायतां दहराधिकरणस्य कः सम्बन्धः इति। तत्र आकाशः उक्तः। दहराकाशः परमात्मा भवतु, अत्र उक्तः आकाशः जीवात्मैव इति शङ्कया सङ्गतिः। आकाशो हवै नामरूपयोः निर्वहिता तेरन्तरा तदमृतं तद्ब्रह्म तदमृतम् इति। अस्य अधिकरणस्य विशेषः कश्चित् वर्तते। पूर्वपक्षरीत्या सिद्धान्तरीत्या च अर्थवर्णनं भगवता भाष्यकारेणैव कृतमस्ति। पूर्वपक्षरीत्या सिद्धान्तरीत्या च वाक्यार्थवर्णनं भगवता भाष्यकारेणैव कृतमस्ति। तत्र संशयः वर्तते, आकाशशब्दनिर्दिष्टः मुक्तात्मा उत परमात्मा इति।
आकाशशब्दनिर्दिष्टः भूताकाश इति अत्र शङ्का नास्त्येव। अत्रत्य विशेषणानि भूताकाशे न सम्भवन्ति, अतः भूताकाश इति प्रश्न एव नास्ति। परन्तु मुक्तात्मा वा परमात्मा वा इति संशयः। तत्र पूर्वपक्षी मन्यते मुक्तात्मा इति। कथं मुक्तात्मा इत्युच्यते? अश्वैव रोमाणि विधूय पापं चन्द्रैव राहोर्मुखानि प्रमुच्य भूत्वा शरीरमकृतं कृतात्मा ब्रह्मलोकम् अभिसम्भवामि इति मुक्तात्मा अनन्तरप्रकृतः वर्तते। अनन्तरप्रकृतः इत्यस्य अर्थः पूर्ववाक्ये प्रकृतः इत्यर्थः। यद् अनन्तरं नाम पश्चात् इति नार्थः। यदव्यवीतपूर्वं मुक्तात्मा प्रकृतः वर्तते। छान्दोग्ये अश्वैव रोमाणि विधूय पापं चन्द्रैव राहोर्मुखात् प्रमुच्य। अत्र अन्वयः एवं वक्तव्यः, अश्वः रोमाणि इव पापं विधूय, पुरुषः उपासकः राहोर्मुखात् चन्द्रैव पापात् प्रमुच्य, पुरुषः प्रमुच्य इत्यर्थः। धूत्वा शरीरम् अकृतं कृतात्मा ब्रह्मलोकम् अभिसम्भवामि इति। ते यदन्तरा इत्युच्य नामरूप विनिर्मुक्तस्य तस्य अभिधानात्। ते यदन्तरा, ते नामरूपे यदन्तरा इत्यस्ति। पूर्वपक्षे कः अर्थः इति चेत् नामरूप अस्पृष्टत्वम् उच्यते। ते यदन्तरा, यं पुरुषम् अन्तरा, यं पुरुषं विहाय नामरूपे भवतः। मुक्तात्मानं विहाय नामरूपे भवतः। तत्र पूर्वं नामरूपयोः निर्वहिता इत्यस्ति। तद् नामरूपयोः निर्वहिता इत्यस्य नामरूपनिर्वूढा इत्यर्थः। नामरूपनिर्वूढत्वं भगवतो धर्मः किल। भगवतो धर्मः किल, तत् कथं मुक्ते भविष्यति इति चेत् निर्वहिता इत्यस्य आश्रयः इत्यर्थः। नामरूप आश्रयः। पूर्वावस्थायां देवमनुष्यादि नामरूपाश्रयः आसीत्। इदानीं नामरूपे यं विना भवतः मुक्तावस्थायां स एव हि देवादिरूपाणि नामानि च पूर्वम् अभिभृत, पूर्वम् अभिभृत, पूर्वं भृतवान्, पूर्वं धृतवान्। तस्यैव नामरूप विनिर्मुक्ता साम्प्रतिकी अवस्था भवति। अतएव तद्ब्रह्म तदमृतम् इति। ब्रह्मत्वम् अमृतत्वं च कथं भवति? इदानीन्तन अवस्था अमृतत्वं मर्त्यरहितत्वं, तत्र अथवा अमृतत्वं सुखरूपत्वं, तद्ब्रह्म ब्रह्मण बृहत्वं धर्मभूतज्ञानद्वारा आनन्त्यम्। आकाशशब्दस्य तस्मिन्नपि असङ्कुचितप्रकाशयोगादो बोध्यते। आकाशशब्दः असङ्कुचितप्रकाशः कस्य वर्तते किल? धर्मभूतज्ञानद्वारा। ननु दहरवाक्यशेषत्वात् अस्य स एव दहराकाश अयमिति प्रतीयते इति चेत् तत्र उच्यते तस्य च परमात्मत्वं निर्णीतं नैवं सत्यं। दहरवाक्यशेषः अयं। दहरवाक्ये तु दहराकाशस्य परमात्मत्वं निर्णीतम्। अस्यापि आकाशस्य परमात्मं किल वक्तव्यम् इति चेत् प्रजापतिवाक्येन मध्ये व्यवधानं दृश्यते। प्रजापतिवाक्यं तु जीवविषयकम्। प्रजापतिवाक्ये च प्रत्यगात्मनः मुक्त्यवस्थान्तं रूपम् अभिहितम्। प्रजापतिवाक्ये पुरुषस्वरूपमेव उक्तम्। जाग्रत् स्वप्न सुषुप्त्यादि अवस्थायां पुरुषः कथमस्ति इति उपाद्य अनन्तरं शुद्धस्वरूपं य आत्मा अपगतपात्मा इति वाक्येन उक्तं वर्तते। अनन्तरं च विधूय पापम् इति स एव मुक्तावस्थः प्रस्तुतः।
अतः अत्र आकाशः मुक्तात्मा इति। अतः मुक्तस्य अनन्तरप्रकृतत्वात् इति अस्ति किल, अनन्तरम् इति चेत् पश्चादित्येव अर्थः वक्तव्यः। अव्यवहितमित्यर्थे अनन्तरशब्दः वर्तते, परन्तु ग्रन्थे उपनिषद्ग्रन्थे अनन्तरे वर्तते इति भाति। अतः अत्र आकाशः मुक्तात्मा।